ओम श्री गणेशाय नमः। श्री सूर्यनारायणाय नमः। जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतो अस्मि दिवाकरं। धौम्योवाच सूर्योर्यमा भगत्पष्टा पूषार्कः सविता रविः गभस्तिमानजं कालो मृत्युधर्ता प्रभाकरः। पृथिव्या पश्चतेजश्च खंवायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधो अंगारकः एव च। इंद्रो विश्ववान् दीप्तांशु शुचिशौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कंदो वे वरुणो यमः। वैद्युतो जठराग्निरन्धेनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः। कालाकाष्ठामुहूर्ताश्च क्षपायमास्तथा क्षणा। संवत्सरो करो वत्सः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तसनातनः। कालाध्यक्षः प्रदाध्यक्षो विश्वकर्मा तमो नदुः। वरुणः सागरोश्चैव जीवमूतो जीवनोरिह। भूताश्रयो भूतपतिः सर्वलोकान् नमस्कृतः। षष्ठा संहत्सरो वह्नि सर्वस्यादिरलोलपु। अनन्तकपिलो भानु कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधातो निचेखिता। मनः सुपर्णो भूतादि शीघ्रः प्राणधारकः। धन्वन्तरिर्धूर्मकेतु रादिदेवोदितेः सुतः। द्वादशात्मारविन्द्राक्ष पितामाता पितामह। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम्। देहकर्ता प्रसन्नात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मतः सूक्ष्मात्मा मैत्रेयकरुणान्वितः। ओम श्री गणेशाय नमः। श्री सूर्यनारायणाय नमः। जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतो अस्मि दिवाकरं। धौम्योवाच सूर्योर्यमा भगत्पष्टा पूषार्कः सविता रविः गभस्तिमानजं कालो मृत्युधर्ता प्रभाकरः। पृथिव्या पश्चतेजश्च खंवायुश्च परायणम्। सोमो बृहस्पतिः शुक्रो बुधो अंगारकः एव च। इंद्रो विश्ववान् दीप्तांशु
शुचिशौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वे वरुणो यमः वैद्युतो जठराग्निश्रन्धेनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कालाकाष्ठामुहूर्ताश्च क्षपायमास्तथा क्षणा संवत्सरो करो वत्सः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तसनातनः कालाध्यक्षः प्रदाध्यक्षो विश्वकर्मा तमो नदुः वरुणः सागरोश्चैव जीवमुतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोकान् नमस्कृतः षष्ठासंहस्सरो वह्नि सर्वस्यादिरलोलपु अनन्तकपिलो भानु कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिचेक्षिता मनः सुपर्णो भूतादि शीघ्रः प्राणधारकः धन्वन्तरिर्धूर्मकेतु रादिदेवोदितिः सुतः द्वादशात्मारविन्द्राक्ष पितामाता पितामह स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् देहकर्ता प्रसन्नात्मा विश्वात्मा विश्वतोमुखः चराचरात्मतः सूक्ष्मात्मा मैत्रेयकरुणान्वितः ॐ श्रीगणेशाय नमः श्रीसूर्यनारायणाय नमः जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतो अस्मि दिवाकरं धौम्योवाच सूर्योर्यमा भगत्पष्टा ऊर्षार्कः सविता रविः गभस्तिमानजं कालो मृत्युधर्ता प्रभाकरः पृथिव्या पश्चतेजश्च खंवायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधो अंगारकः एव च इंद्रो विश्ववानदीप्तांशु शुचिशौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वे वरुणो यमः वैद्युतो जठराग्निश्रन्धेनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कालाकाष्ठामुहूर्ताश्च क्षपायमास्तथा क्षणा संवत्सरो करो वत्सः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तसनातनः
कालाध्यक्षः प्रदाध्यक्षो विश्वकर्मा तमो नदुः वरुणः सागरोश्चैव जीवमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोकान् नमस्कृतः षष्ठासंहस्सरो वह्नि सर्वस्यादिरलोलपु अनन्तकपिलो भानु कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिचेक्षिता मनः सुपर्णो भूतादि शीघ्रः प्राणधारकः धन्वन्तरिर्धूर्मकेतु रादिदेवोदितेः सुतः द्वादशात्मारविन्द्राक्ष पितामाता पितामह स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् देहकर्ता प्रसन्नात्मा विश्वात्मा विश्वतोमुखः चराचरात्मतः सूक्ष्मात्मा मैत्रेयकरुणान्वितः। ॐ श्रीगणेशाय नमः। श्रीसूर्यनारायणाय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतो अस्मि दिवाकरम्। धौम्योवाच सूर्योर्यमा भगत्पष्टा पूषार्कः सविता रविः गभस्तिमानजं कालो मृत्युधर्ता प्रभाकरः। पृथिव्या पश्चतेजश्च खङ्वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अङ्गारकः एव च। इन्द्रो विश्ववानदीप्तांशु शुचिशौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वे वरुणो यमः। वैद्युतो जठराग्निरन्धेनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः। कालाकाष्ठामुहूर्ताश्च क्षपायमास्तथा क्षणा। संवत्सरो करो वत्सः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तसनातनः। कालाध्यक्षः प्रदाध्यक्षो विश्वकर्मा तमो नदुः वरुणः सागरोश्चैव जीवमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोकान् नमस्कृतः। षष्ठासंहस्सरो वह्नि सर्वस्यादिरलोलपु अनन्तकपिलो भानु कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिचेक्षिता मनः सुपर्णो भूतादि शीघ्रः प्राणधारकः धन्वन्तरिर्धूर्मकेतु रादिदेवोदितेः सुतः द्वादशात्मारविन्द्राक्ष
पिता माता पितामह स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् देहकर्ता प्रसन्नात्मा विश्वात्मा विश्वतोमुखः चराचरात्मतः मैत्रेयकरुणान्वितः। ॐ श्रीगणेशाय नमः। श्रीसूर्यनारायणाय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतो अस्मि दिवाकरम्। धौम्योवाच सूर्योर्यमा भगत्पष्टा पूर्षार्कः सविता रविः गभस्तिमानजं कालो मृत्युधर्ता प्रभाकरः। पृथिव्या पश्चतेजश्च खंवायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अंगारकः एव च। इंद्रो विश्ववानदीप्तांशु शुचिशौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कंदो वे वरुणो यमः। वैद्युतो जठराग्निरन्धेनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः। कालाकाष्ठामुहूर्ताश्च क्षपायमास्तथा क्षणा। संवत्सरो करो वत्सः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तसनातनः। कालाध्यक्षः प्रदाध्यक्षो विश्वकर्मा तमो नधुः। वरुणः सागरोश्चैव जीवमुतो जीवनोरिह। भूताश्रयो भूतपतिः सर्वलोकान् नमस्कृतः। षष्ठा संहत्सरो वह्नि सर्वस्यादिरलोलपु। अनन्तकपिलो भानु कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधातुनिचेक्षिता। मनः सुपर्णो भूतादि शीघ्रः प्राणधारकः। धन्वन्तरिर्धूर्मकेतु रादिदेवोदितेः सुतः। द्वादशात्मारविन्द्राक्ष पिता माता पितामह स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् देहकर्ता प्रसन्नात्मा विश्वात्मा विश्वतोमुखः चराचरात्मतः मैत्रेयकरुणान्वितः। ॐ श्रीगणेशाय नमः। श्रीसूर्यनारायणाय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतो अस्मि दिवाकरम्। धौम्योवाच सूर्योर्यमा भगत्पष्टा पूर्षार्कः सविता रविः गभस्तिमानजं कालो मृत्यु
मृत्युधर्ता प्रभाकरः पृथिव्यापश्च तेजश्च खङ्वायुश्च परायणम् सोमो बृहस्पतिः शुक्रो बुधो अंगारकः एव च इंद्रो विश्ववानदीप्तांशु शुचिशौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कंदो वे वरुणो यमः वैद्युतो जठराग्निरन्धेनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कालाकाष्ठामुहूर्ताश्च क्षपायमास्तथा क्षणा संवत्सरो करो वत्सः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तसनातनः कालाध्यक्षः प्रदाध्यक्षो विश्वकर्मा तमो नदुः वरुणः सागरोश्चैव जीवमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोकान् नमस्कृतः षष्ठा संहत्सरो वह्नि सर्वस्यादिरलोलपु अनन्तकपिलो भानु कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातो निचेखिता मनः सुपर्णो भूतादि शीघ्रः प्राणधारकः धन्वन्तरिर्धूर्मकेतु रादिदेवोदितिः सुतः द्वादशात्मारविन्द्राक्ष पिता माता पितामह स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् देहकर्ता प्रसन्नात्मा विश्वात्मा विश्वतोमुखः चराचरात्मतः सूक्ष्मात्मा मैत्रीयकरुणान्वितः